स्वाहा यमाय सर्वकान्तदेवाय दूताभिः यमः यज्ञागस्य जज्ञादारङ्गतः स्वाहा प्रजापते नप्तरेणान्यविश्वाजोतानुपरदापभोव यत्कामास्तैर्भवसन्नास्तवैकस्यां स्वाहा शनैश्वरग्रहाय तन्नमः। ओम ओम ह्रीं स्फुर स्फुर प्रस्फुर प्रस्फुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम मागः कः वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं स्फुर स्फुर प्रस्फुर प्रस्फुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं स्फुर स्फुर प्रस्फुर प्रस्फुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं स्फुर स्फुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर प्रसुर स्वाहा घोर तनुरूप चट चट प्रचट प्रचट मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। सुर सुर प्रसुर प्रसुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं सुर सुर चट चट प्रचट प्रचट मम मम गह गह वंदे वंदे गहते गहते हंबर स्वाहा। ओम ह्रीं स्फुर स्फुर प्रस्फुर प्रस्फुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम मम गह गह वंदय वंदय घातय घातय हंबर स्वाहा स्वाहा। ओम ह्रीं स्फुर स्फुर प्रस्फुर प्रस्फुर घोर घोर तनुरूप चट चट प्रचट प्रचट मम मम गह गह वंदय वंदय घातय घातय हंबर स्वाहा स्वाहा। ओम ह्रीं स्फुर स्फुर प्रस्फुर घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वदुर्गेभ्यो नमस्ते सर्वत्ररूपेभ्यः स्वाहा। घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यः नमस्ते सर्वत्ररूपेभ्यः स्वाहा। घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते सर्वत्ररूपेभ्यः स्वाहा। अघोराय नमः। अनेन अघोरा सहित नवग्रह मृत्यु शनैश्चरग्रह मूलमन्त्रहोमेन भगवान् सर्वात्मन् श्री यज्ञेश्वर सुप्रीनाथो यज्ञेश्वरार्पणमस्तु। अस्य यजमानस्य सङ्कल्पित नानागोत्रेद्भवस्य नानानामधेयस्य यजमानस्य दम्पत्योः अन्योन्य दाम्पत्य अनुराग सिद्ध्यर्थं यजमानस्य सर्वकार्येषु दिग्विजेता सिद्ध्यर्थम् अपमृत्युभयदोषनिवारणार्थम् अन्योन्य ब्राह्मण सहायेन कालीसहित कालभैरव मूलमन्त्र हवनाख्यं कर्म करिष्ये। ओम ओम क्लीं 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 ह्रीं ह्रीं ह्रों ह्रों दक्षिणकालके क्लीं क्लीं ह्रीं ह्रीं ह्रों ह्रों हंबर स्वाहा। ओम क्लीं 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 ह्रीं ह्रीं ह्रों ह्रों दक्षिणकालके क्लीं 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 ह्रीं ह्रीं ह्रों ह्रों हंबर स्वाहा। ओम क्लीं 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 ह्रीं ह्रीं ह्रों ह्रों दक्षिणकालके क्लीं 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 ह्रीं ह्रीं ह्रों ह्रों हंबर स्वाहा। ओम क्लीं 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 ह्रीं ह्रीं ह्रों ह्रों। दक्षिणकालके क्लीं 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 ह्रीं ह्रीं रों रों हुं फट् स्वाहा। ॐ क्लीं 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 ह्रीं ह्रीं रों रों दक्षिणकालके क्लीं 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 ह्रीं ह्रीं रों रों हुं फट् स्वाहा। ॐ क्लीं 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 ह्रीं ह्रीं रों रों दक्षिणकालके क्लीं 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 ह्रीं ह्रीं रों रों हुं फट् स्वाहा। ॐ क्लीं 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 ह्रीं ह्रीं रों रों दक्षिणकालके क्लीं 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 ह्रीं ह्रीं रों रों हुं फट् स्वाहा। ॐ क्लीं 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 ह्रीं ह्रीं रों रों दक्षिणकालके क्लीं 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 ह्रीं ह्रीं रों रों हुं फट् स्वाहा। ॐ क्लीं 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 ह्रीं ह्रीं रों रों दक्षिणकालके क्लीं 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 ह्रीं ह्रीं रों रों हुं फट् स्वाहा। ॐ क्लीं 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 ह्रीं ह्रीं रों रों हुं फट् स्वाहा। ॐ क्लीं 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 ह्रीं ह्रीं रों रों दक्षिणकालिके क्लीं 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 ह्रीं ह्रीं रों रों हुं फट् स्वाहा। ॐ क्लीं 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 ह्रीं ह्रीं रों रों दक्षिणकालिके क्लीं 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 ह्रीं ह्रीं रों रों हुं फट् स्वाहा। ॐ क्लीं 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 ह्रीं ह्रीं रों रों दक्षिणकालिके क्लीं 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 ह्रीं ह्रीं रों रों हुं फट् स्वाहा स्वाहा। दक्षिणकाली देवतायै इदं नमः। ॐ तां कात्यायनाय कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् स्वाहा। ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। कालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। अनेन कालभैरव महाकाली सहित महाभैरवस्वामी देवता होमेन भगवान् सर्वात्मा श्री यज्ञेश्वर सुप्रीनाथ यज्ञेश्वरार्पणमस्तु। अस्य यजमानस्य संकल्पित नानागोत्रोद्भवस्य नानानामधेयस्य कुमारस्य कुमार्याः जन्मजातकरीत्या सर्वकार्यदिग्विजेता सिद्ध्यर्थं सर्वशत्रुपलायनसिद्ध्यर्थं सर्वविध प्रतिबन्धकनिवृत्तिद्वारा आनुकूल्यताबल सर्वकार्य आनुकूल्यताबलसिद्ध्यर्थम् अन्योन्यब्राह्मणसहायेन सुदर्शन मूलमन्त्रसहित सुदर्शन मालामन्त्रसहित सुदर्शन गायत्री हवनाख्यं यथाशक्ति हवनाख्यं कर्म करिष्ये। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय ब्रह्माय परमात्मने परकर्ममन्त्रयन्त्रमन्त्राणामन्त्रणाचार्मोदे ओम नमो भगवते महासुदर्शनाय दीप्रे सप्रदिक्षोपणाय हुं फट् कर्मणे परञ्ज्योतिषे स्वाहा स्वाहा। ओम सहस्रार हुं फट् स्वाहा। सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः चक्रः प्रचोदयात् स्वाहा। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय ब्रह्मवरदाय परमात्मने परकर्ममन्त्रयन्त्रतन्त्राचार्मोदे ओम नमो भगवते महासुदर्शनाय दीप्रे ज्वालाप्रीताय सर्वदिक्षोपणहराय हुं फट् कर्मणे परञ्ज्योतिषे स्वाहा स्वाहा। ओम सहस्रारं फट् स्वाहा। सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः चक्रः प्रचोदयात् स्वाहा। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय पराय ब्रह्मवरदाय परमात्मने परकर्ममन्त्रयन्त्रतन्त्रामोदे ओम नमो भगवते महासुदर्शनाय दीप्रे ज्वालाप्रीताय सर्वदिक्षोपणहराय हुं फट् कर्मणे परञ्ज्योतिषे स्वाहा स्वाहा। ओम सहस्रारं फट् स्वाहा। सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः चक्रः प्रचोदयात् स्वाहा। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय ब्रह्मवरदाय परकर्ममन्त्रयन्त्रतन्त्रामोदे। ओम नमो भगवते महासुदर्शनाय दीत्रे ज्वालापरीताय सर्वदिक्षोभणाय ओम खट्कर्मणे प्रज्वलते स्वाहा स्वाहा। ओम सहस्रारं फट् स्वाहा। सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः चक्रः प्रचोदयात् स्वाहा। పరాయ పంగపుర ఇంకా ద్వాదశం ఉన్నాయి అది. ఓం పరమాత్మనే పరకర్మ మంత్రయంత్ర తత్రాౌషధాస్త్రహస్రానుమోదే ఓం నమోదే మహాసుదర్శనాయ దీత్రే జ్వాలాపరీతాయ సర్వదిక్షోభణాయ ఓం బ్రహ్మణే పరంజ్యోతిరే నమః స్వాహా। ఓం సహస్రారం ఫట్ స్వాహా। సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి తన్నః చక్రః ప్రచోదయాత్ స్వాహా। ఓం క్లీం కృష్ణాయ గోవిందాయ గోపీజనవల్లభాయ పరాయ పరమ పరదాయ పరమాత్మనే పరకర్మ మంత్ర యంత్ర తంత్ర ఔషధ హస్రహస్రానం వరదం వరముచ్చార్మోదే మోదే ఓం నమో తే మహాసుదర్శనాయ దీత్రే జ్వాలాపరీతాయ సర్వదిక్షాపనహరాయ హుం బ్రహ్మణే పరంజ్యోతిరే నమః స్వాహా। ఓం సహస్రారం ఫట్ స్వాహా। ఓం సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి తన్నః చక్రః ప్రచోదయాత్ స్వాహా। ఓం క్లీం కృష్ణాయ గోవిందాయ గోపీజనవల్లభాయ పరాయ పరమ పరదాయ పరమాత్మనే పరకర్మ మంత్ర యంత్ర తంత్ర ఔషధ వరదం వర మృత్యోర్మోదే మోదయ ఓం నమో భగవతే మహాసుదర్శనాయ దీత్రే జ్వాలాపరీతాయ సర్వదిక్షాపణహరాయ ఓం ఫట్ బ్రహ్మణే పరంజ్యోతిరే నమః స్వాహా। ఓం సర్వం సహస్రారం ఫట్ స్వాహా। ఓం సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి తన్నః చక్రః ప్రచోదయాత్ స్వాహా। ఓం క్లీం కృష్ణాయ గోవిందాయ గోపీజనవల్లభాయ పరాయ పరమపురుషాయ పరమాత్మనే పరకర్మ మంత్ర యంత్ర తంత్ర ఔషధ అస్త్రశస్త్రాణి సంహర సంహర మృత్యోర్మోచయ మోచయ। ఓం నమో భగవతే మహాసుదర్శనాయ దీప్త్రే జ్వాలాపరీతాయ సర్వదిక్షోభణహరాయ హుం ఫట్ బ్రహ్మణే పరంజ్యోతిషే స్వాహా। ఓం హుం ఫట్ స్వాహా। సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి తన్నః ప్రచోదయాత్ స్వాహా। ఓం క్లీం కృష్ణాయ గోవిందాయ గోపీజనవల్లభాయ పరాయ పరమ పరదాయ పరమాత్మనే పరకర్మ మంత్ర యంత్ర తంత్ర ఔషధ అస్త్రశస్త్రాణి మృత్యోర్మోదే మోదయ ఓం నమో భగవతే మహాసుదర్శనాయ దీప్త్రే జ్వాలాపరీతాయ సర్వదిక్షోభణహరాయ ఓం బ్రహ్మణే పరంజ్యోతిరే నమః స్వాహా స్వాహా। ఓం సహస్రారం ఫట్ స్వాహా। సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి తన్నః చక్రః ప్రచోదయాత్ స్వాహా। ఓం క్లీం పరాయ పరమ పరదాయ పరమాత్మనే పరకర్మ మంత్ర యంత్ర తంత్ర ఔషధ సహస్రాణి సంహర సంహర ప్రత్యోర్మోదయ మోదయ ఓం నమో భగవతే మహాసుదర్శనాయ దీప్త్రే జ్వాలాపరీతాయ సర్వదిక్షోభణహరాయ ఓం ఫట్ బ్రహ్మణే పరంజ్యోతిరే నమః స్వాహా। ఓం సహస్రారం ఫట్ స్వాహా। సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి తన్నః చక్రః ప్రచోదయాత్ స్వాహా। ఓం క్లీం కృష్ణాయ గోవిందాయ గోపీజనవల్లభాయ పరాయ పరమ పరదాయ పరమాత్మనే పరకర్మ మంత్ర యంత్ర తంత్ర ఔషధ అస్త్రశస్త్రాణి సంహర సంహర మృత్యోర్మోదయ మోదయ ఓం నమో భగవతే మహాసుదర్శనాయ దీప్త్రే జ్వాలాపరీతాయ సర్వదిక్షోభణహరాయ ఓం ఫట్ బ్రహ్మణే పరంజ్యోతిరే నమః స్వాహా స్వాహా। సుదర్శనాయ సహస్రారం ఫట్ స్వాహా। సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి తన్నః చక్రః ప్రచోదయాత్ స్వాహా। సుదర్శన మహాజ్వాల కోటి సూర్య సమప్రభ అజ్ఞానాందస్య మే దేవ విష్ణోర్మార్గం ప్రదర్శయ స్వాహా। సుదర్శనాయ అనేన విజయవల్లి చక్రవల్లి సమేత మహాసుదర్శన హోమేన భగవాన్ సర్వార్థ శ్రీ విఘ్నేశ్వర సుప్రీనాథ విఘ్నేశ్వరార్పణమస్తు। తదః महालक्ष्मी हवनं करिष्ये। अस्य यजमानस्य संकल्पित नानागोत्रोद्भवस्य नानानामधेयस्य कुमारस्य कुमार्याः जन्मजातकरीत्या अन्योन्य दाम्पत्य सुखजीवन प्राप्त्यर्थं शीघ्रमेव कुमारस्य कुमार्याः जन्मजातकरीत्या विवाह विषये प्रतिबन्धकदोषनिवृत्तिद्वारा शीघ्रमेव कल्याणयोग्यताबलसिद्ध्यर्थम् अन्योन्य दाम्पत्य सुखजीवन प्राप्त्यर्थं विशेषतः यजमानस्य व्यापाररीत्या उद्योगरीत्या व्यवहाररीत्या समस्तविध आनुकूल्यता बलसिद्धिद्वारा राजद्वारे राजमुखे अष्टलक्ष्मी देवता अनुग्रह प्रसाद सिद्ध्यर्थम अन्योन्य ब्राह्मण सहायेन लक्ष्मी मूलमंत्र संपुटित लक्ष्मी सूक्त हवनाख्यं कर्म करिष्ये। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद महालक्ष्मी नमः। हिरण्यवनं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद ह्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। तामावहरवेदलक्ष्मीन कामिनीं श्यामरण्यं विन्दे जङ्गामशम्बरुदानः। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। देवी सदा श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। ईश्वरेण सर्वभूतानां श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। ॐ मनसक्काममागोतिं वाचः सत्यमधीमहि श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। कर्दमेन श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। कर्ता आपत्स्रदन्तदन्तानि विज्ञेतपरमे गृहे निजरे मातरं श्रियं वारे मे कुले। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। आर्द्रां यत्करणें आर्द्रां पुष्करणें मुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यें लक्ष्मीं चारवेदां ममावह। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। ॐ आर्द्रां यत्करणें वर्णां हेममालिनीं सूर्यां हिरण्यें लक्ष्मीं चारवेदां ममावह। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। तां यस्यां हिरण्यं प्रमोदङ्गवदाश्वाश्वानिन्दयम्बरजानः। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। यश्रियः प्रेरो भूत्वा जुहुयाराजमङ्गः श्रियः पञ्चदः चण्ड श्रीकाम सरञ्जमेत। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। शक्तिमदिदवनापनन्दो यत्र धीरामनसा वाचमक्रत अत्रा सखा यत्सख्यानि जानते भद्रेजां लक्ष्मीर्निहिताति भाति। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रदीद प्रदीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। महालक्ष्म्या इदं नमः। अनेन महालक्ष्मी संपुटितः श्रीसूक्तमन्त्र ॐ महालक्ष्मी मन्त्र संपुटितः श्रीसूक्तहोमेन भगवान् सर्वात्मन् श्री यज्ञेश्वरः सुप्रीणातो यज्ञेश्वरार्पणमस्तु। अस्य यजमानस्य सङ्कल्पित नानागोत्रोद्भवस्य नानानामधेयस्य कुमारस्य कुमार्याः जन्मजातकरीत्या पादादिनखशिखपर्यन्तं समस्त अवयवेषु शरीरदृढ आरोग्यदाबलसिद्ध्यर्थं बालारिष्टदोषनिवृत्त्यर्थं गण्डदोषनिवृत्तिद्वारा सम्पूर्णदेह आरोग्यदाबलसिद्ध्यर्थं मृत्युञ्जयदेवता अनुग्रहप्रसादसिद्धिद्वारा सम्पूर्णदेह आरोग्यदाबलसिद्ध्यर्थम् अन्योन्यब्राह्मणसहायेन मृत्युञ्जय मूलमन्त्रहवनाख्यं कर्म करिष्ये। ध्यानम् अच्छस्वच्छारविन्दस्थितिर्भयकराङ्कस्थितं पूर्णकुम्भं द्वाभ्यां वेदाक्षमाले निजकरकमलाभ्यां घटौ नित्यपूर्णा द्वाभ्यां तौ च स्रवन्तौ शिरसि शशिकला बन्धुरे प्लावयन्तौ देहं देवो दधानः प्रतिशतु विशदा कल्पजातः श्रियन्नः। ओम होम होम जोम ओम सः ओम भोर्भुवस्वस्त्र्यम्बकैरामहे सुगन्धिं पुष्यवर्धनां रमारकमे बन्धनां मुच्चमुक्षीयमामृताः। ओम स्वाहा ओम भुवः ओम भोः ओम सः ओम जं ओम होम ओम स्वाहा स्वाहा। ओम होम ओम जं ओम सः ओम भोः ओम भुवः ओम स्वाहा। ओम भोर्भुवस्वस्त्र्यम्बकैरामहे सुगन्धिं पुष्यवर्धनां रवारकमे बन्धनां मुच्चमुक्षीयमामृताः। ओम स्वाहा ओम भुवः ओम भोः ओम सः ओम जं ओम होम ओम ओम स्वाहा स्वाहा। ओम होम ओम जं ओम सः ओम भोः ओम भुवः ओम स्वाहा। त्र्यम्बकैरामहे सुगन्धिं पुष्यवर्धनां रवारकमे बन्धनां मुच्चमुक्षीयमामृताः। ओम स्वाहा ओम भुवः ओम भोः ओम सः ओम जं ओम होम ओम स्वाहा स्वाहा। ओम परम स्वाहा। अपैतवत्सवन्दं नागन्नैव सदा नाभैन्द्रात पर्णमनस्य वाविनश्रियदाग रयस्सरदानस्य देवते स्वाहा। मृत्युञ्जयाय नमः। अनेन मृत्युञ्जय होमेन भगवान् सर्वात्मन् श्री सर्वापमृत्युदोषपरिहारोऽस्तु। अस्य यजमानस्य सङ्कल्पित नानागोत्रोद्भवस्य नानानामधेयस्य कुमारस्य कुमार्याः जन्मजातकरीत्या समस्तविध सर्वग्रह बाधा निवृत्तिद्वारा सर्वग्रह शान्त्यर्थं सर्वग्रह क्रूरफलनिवृत्तिद्वारा सौम्यफलसिद्ध्यर्थं सर्वग्रह अधिष्ठानदेवतां सृष्टिस्थितिलयकारका मध्ये लयकारकदेवतां रुद्रप्रीतये अन्योन्य ब्राह्मण सहायेन यथाशक्ति रुद्रहवने विनियोगः। नमः शंकरादिमाशादनाभ्यामहामयस्वराजवृन्दादनायकाभ्यामहामयस्वराजवृन्दादनायकाभ्यामः शिवद्राजद्रवकृत्पादनाय नमः शिवाजोष्टवादनेत्रत्राजभद्राजद्रवकृत्पादने हस्त्राय भोर्भोस्रेदिग्बन्धः ध्यानम् आवादानवस्त्रान्तभवन ब्रह्माण्डमावेश्वरज्योतिष्पादकलिङ्गपूर्णेन्दुवान्तामधेयस्तोकापद्रोकर्मीजमनिजः रुद्रानुवाकान्ध्यवन्ध्यायेनेप्सिते ते द्रवदा विप्रोसिञ्जे शिवं ब्रह्माण्डव्याप्तदेहाप्रसदे मरुजा भ्रासमानावदङ्गे गण्डे काला कवर्ताललितकला चण्डकोदण्डहस्ता चक्ररुद्राकमाला सुललितवशाम्भवामूर्तिभेदा रुद्राश्रेरुद्रलोक्तप्रकटितवा न प्रयच्छन्द साक्ष्या। ॐ नमः शम्भवे नमः। ओम नमस्ते ओम नमो नमो ओम नमो शञ्चमे मयश्चमे स्वाहा। ओम नम नमस्ते रुद्रमन्योधोजवे नमः। नमस्ते सदने बाहुभ्यामुदरे नमः स्वाहा। స్వాహ చెప్పండి మీరు. రుద్రాయ వెయ్యండి, నేను అంత్యం చెప్తాను. నేను రుద్రాయ నమ చెప్తా, మీరు స్వాహ చెప్పండి. రుద్రాయ నమ. पितरमोदमातरं प्रियमानः सर्वद्रैः स्वाहा। मानस्सकेतने यमानायुष्मानकोष्मान्नो अस्ये शरीरिका वीरान्मानः द्रवावदेन्द्रविष्णुदमोदमदेते स्वाहा। वारात्ते गोकमरवरग्ने क्षेतिराय शुभ नमस्ते सुरक्षाधनाद ब्राह्मण शर्मेच्छदवरा स्वाहा। सहिस्रङ्गत्रयेव नमः भीमवात्मग्न राजरित्रैरत्रस्तवानो निण्डयस्तनन्देन स्वाहा। परिणामरत्रस्य हेतर्वणत्वयत्तेतस्य धर्मदर्घायोः अवस्त्रामकवत्तस्तनश्रवेण्डस्तोकायतनयामिनय स्वाहा। बीजस्तपरपरमशिवान समामव परमेरक्षायतनदागतमदानादर्मनागम्यप्रदागे स्वाहा। विगरविलोहितनमस्ते स्तुवः यास्ते दास्रमा हेतयोन्यमस्तनमन्दा स्वाहा। सहस्रानदासदाबाहोस्तव हेतयः स्वाहा। सहस्रानदाश्रय रुद्रारभूम्याः तेजापिण्डाश्रय स्वाहा। अस्न्न हत्यन्नवेन्दरिक्षे भवादि तेजापिण्डाश्रय स्वाहा। नीलग्रीवा श्रीकण्ठा सर्वाणाः कमाद्राः तेजापिण्डाश्रय स्वाहा। हे रक्षेरस्यन्द्र नीलग्रीवा विलोहिताः तेजापिण्डाश्रय स्वाहा। हे भूता ये वृक्षेरस्यन्द्र नीलग्री ये भूतानामधिपरेव चकारकवर्धिनः तेजापिण्डाश्रय स्वाहा। हे अन्ये वैद्यपात्रे तदनान तेजापिण्डाश्रय स्वाहा। ये पद्मामद्रक्षैलपदाविदः तेजापिण्डाश्रय स्वाहा। ये तीर्थानक्षत्रन्दरकामन्दनः तेजापिण्डाश्रय स्वाहा। हे एतावन्दसभोजागन्दसरजारुद्रादश्रये तेजापिण्डाश्रय स्वाहा। नमो रुद्रेभ्यः ये शामन्नमिज वस्ते नमस्ते नाम स्वाहा। नमो नमस्ते नाम स्वाहा। नमो नमस्ते नाम स्वाहा। स्वाहा। स्वाहा स्वाहा। नमो रुद्राय पाहि स्वाहा। सदाशिवं यजमानस्य सर्वापमर्चन्नस्यत्वायुर्वर्धनां दीर्घमायुः अग्नाविष्णारधारणावर्धन्तमाग्रः जम्नेरवारे ग्रहणः स्वाहा। ओम आदिस्समे गृहस्समे वैदिस्समे गदेस्समे निजस्समे गणस्समे धरस्समे लोकस्समे श्रावस्समे नरस्समे ज्योतिस्समे स्वाहा। देवी गोचरणमहं प्रपद्ये 17 नमः स्वाहा। अग्ने तुम्बालय व्यासान्नन्दर्गानश्च ओषमते स्वाहा। ईशाना दुर्गाः स्वाहा। अग्नेदन्न मम स्वाहा वायुवेदन्न मम सुवस्वाहा सूर्यावेदन्न मम यतस्य कर्मण शरीरनिञ्जद्वामिनि महाकर्म अग्निस्तश्चक्रद्वान्तर्वर्गश्चष्टक शुभदङ्गरोध स्वाहा अग्नेः शिष्टवेदन्न मम भूरग्नेरपृथिवीरमहदेर स्वाहा भूवायुवेद अन्तरिक्षामहदेर स्वाहा स्वराजच्चेरपदेर स्वाहा भूर्भुवस्सुवश्चन्द्रमसे च नक्षत्रेभ्यस्य ऋग्वस्य महदेर स्वाहा। ॐ आपूर्णादेवनं करिष्ये। पूर्णाद्रव्यदेवताभ्यो नमः। अतने देवतस्मात् अमृतमे प्राणामृतमाप प्राणानवेदास्थानं क्वयते। पूर्णाद्रव्यदेवताभ्यो नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि मातरं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि स्नानानन्तरं वस्त्रार्थम् अक्षरान् समर्पयामि यज्ञोपवीतं ब्रह्मं पवित्रं प्रजापतेः सहरं वरस्तादायुष्मगृहं समन्दयज्ञोपवीतं वरमस्यैरः यज्ञोपवीतार्थम् अक्षरान् समर्पयामि गन्धद्वारान्तरादधा नित्यपुष्टाङ्गरेष्णीं सर्वभूतानां तां श्रियं श्रीगन्धं समर्पयामि कुङ्कुमलेपं समर्पयामि अक्षरैः पुष्पैः पूजयामि। ॐ अग्नये नमः तवः नमः दासने नमः कृष्णवत्ने नमः देवमुखाय नमः दत्तपुष्पाय नमः दातवेदाय नमो नमः नानाविधपरमनवत्रपुष्पान् समर्पयामि धूपाग्रयामि ताम्बूलादि सर्वोपचारपूजाः समर्पयामि। आद्येन स्नाद्येन निवेदयामि। ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं व्यानाय स्वाहा ओं दानाय स्वाहा ओं समानाय स्वाहा ओं समुद्रोत्पादने ताम्बूलादि सर्वोपचारपूजाः समर्पयामि। द्वादशगृहीतेन आद्येन सजं पूरयित्वा ओं एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश। ॐ सप्तते अग्ने समिधः सप्त ऋक्वा सप्तरयः सप्तधाम प्रियाणि सप्तहोत्राः सप्तधात्वा इन्दे सप्तयोनिरात्मनः घृतेन स्वाहा। अग्नये साङ्गयैश्वराय नमः। साङ्गाय सपरिवाराय सवाहनाय सवेदाय सशक्तिकाय पुण्ययज्ञः पुरुषाय नमः। इमं महापूर्णाहुतिं होष्यामि नमः स्वाहा। बोलो यज्ञेश्वर भगवान की जय। ओम सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव तिष्ठति। ओम ऋतस्य वायेन मेषाधारामस्मिन् लोके पिन्वमानोपतिष्ठराज्येन जलते रोगाद्यन्ते रोगरोद्धाराधिरेवास्ते रोगवृन्दे परोकामावैव दोद्धार कामानेवावृन्दे वाजस्य प्रथमस्याभिरस्य मूर्धारविष्णयस्याञ्जायनस्य च भुवनस्य भुवनस्याधिपतिश्च स्वाहा। पूर्णाहुतिमुहूर्तः सुमुहूर्तोऽस्तु। एतत्सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त अनुकूलता फलसिद्धिरस्तु। नमस्ताः नमते सरस्वतीनमस्ताः देवललिता भासावीः पूर्णपात्रं यज्ञेश्वराय नमः। लम्बदेवतायामि आवाहयामि आवाहनं पादया पादनाभ्यासयोः स्नानं समर्पयामि नानान्तरमाचमनं वस्त्रयज्ञोपवीतार्थं पुष्पाञ्जलिं समर्पयामि गन्धद्वारान्तरादर्शानित्यपुष्टाङ्गीश्वरीगन्धर्वता यज्ञोपवीतार्थाक्षान् श्रीगन्धं समर्पयामि कुङ्कुमविलेपनं समर्पयामि पुष्पैः पूजाक्षैः पूजामि नमः उदवाय नमः दास्याय नमः देवमुखाय नमः सप्तैपाय नमः ईश्वराय नमो नमः नानाविध परमपत्रोष्पादुपमाग्रापयामि दीपं दर्शयामि धूपदीपानन्तरं। आचमनीयं समर्पयामि। यज्ञेश्वराय नमः। नैवेद्यम् यज्ञेश्वराय नमः। आज्योपहार निवेदयामि। ओम प्राणाय स्वाहा, ओम अपानाय स्वाहा, ओम ज्ञानाय स्वाहा, ओम दानाय स्वाहा, ओम समानाय स्वाहा, ब्रह्मणे स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। आद्यपास्य उत्तरतो अग्नेः ओम श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं देह आरोग्यं देहि मे हव्यवाहन श्रियं देहि मे हव्यवाहन। ओम नमः इति चतुस्सारबन्धं गोब्रह्म भवाय सर्वेभ्यो देवताभ्यो नमः। यज्ञेन यज्ञमन्दिरे वासान् प्रथमान्यासन्न देहनागं महिमानस्सन्दे प्रभोगे राज्यासन्ददेवाः आवाहितं यथास्थानं प्रवेशयामि। शोभनान्ते हेमाय पुनरागमनाय च।